श्री गायत्री अष्टोत्तर शतनाम श्रीगायत्री श्री गायत्री जगन्माता परब्रह्मस्वरूपिणी परमार्थप्रदा जप्या जो विवर्धिनी ब्रह्मास्त्ररूपिणी भव्या त्रिकालब्धेयरूपिणी त्रिमूर्तिरूपा सर्वज्ञा वेदमाता मनोन्मणि बालिका तरुणी वृद्धा सूर्यमण्डलवासिनी मन्दे हदानवध्वंसकारिणी सर्वकारणा हंसारूढा वृषारूढा गरुढारोहिणी शुभा षट्कुक्षिस्त्रिपदा शुद्धा पञ्चशीर्षा त्रिलोचना त्रिवेदरूपा त्रिविधा त्रिवर्गफलदायिनी दशहस्ता चन्द्रवर्णा विश्वामित्रवरप्रदा दशायुधरा नित्या सन्तुष्टा ब्रह्मपूजिता आदिशक्तिर्महाविद्या सुषुम्नाख्या सरस्वती चतुर्विंशत्यक्षराढ्या सावित्री सत्यवत्सला सन्ध्या रात्रिः प्रभाताख्या साङ्ख्यायनकुलोद्भवा सर्वेश्वरी सर्वविद्या सर्वमन्त्रादिरव्यया शुद्धवस्त्रा शुद्धविद्या शुक्लमाल्यानुलेपना सुरसिन्धुसमासौम्य ब्रह्मलोकनिवासिनी प्रणवप्रतिपाद्यार्था प्रणतोद्धरणक्षमा जलाञ्जली सुसन्तुष्टा जलगर्भा जलप्रिया स्वाहा स्वधा सुधा संस्था श्रौषड्वौ सुरभिः षोडशकला मुनिबृन्दनिषेविता यज्ञप्रिया यज्ञमूर्तिः सुखुवाजस्वरूपिणी अक्षमालाधरा चाक्षमाला संस्थाक्षराकृतिः मधुछन्द्रऋषिप्रीता स्वच्छन्दा छन्दसाम्निधिः चतुर्विंशतिमुद्रिका ब्रह्ममूर्तिरुद्रशिखा सहस्रपरमाम्बिका विष्णुहृद्गा चाग्निमुखी शतमध्या दशावरा सहस्रदळ पद्मस्था हंसरूपा निरञ्जना चराचरस्ता चतुरा सूर्यकोटि समप्रभा पञ्चवर्णमुखी धात्री चन्द्रकोटि शुचिस्मिता महामाया विचित्राङ्गी मायाबीजनिवासिनी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा जगद्दिथा मर्यादापालिका मान्या महामन्त्रफलप्रदा इत्यष्टोत्तरनामानि गायत्र्या प्रोक्तवान् मुनी येतदष्टोत्तरशतं नित्यं भक्तियुतः शुचिः त्रिसन्न्यं यः पठेत् सर्वमन्त्रसिद्धिमवाप्नुयात् इति श्रीवसिष्ठप्रोक्त श्री अष्टोत्तरशतनामस्तोत्रम्